प्रधानमंत्री नरेंद्र मोदी इटली ब्रिटेन इत्यनयोः देशयोः 5 दिवसीयः यात्रानिरतः। प्रधानमंत्री रोम इत्यत्र आयोज्यमानस्य G20 उपवेशने भागं ग्रहणं करिष्यति। सम्मेलनस्य अपरे भागे एषः स्वकीयेन समकक्षेन अपि करिष्यति मेलनम्। प्रधानमंत्री स्वकीयस्य यात्रायाः द्वितीयचरणे ग्लासगो इत्यत्र COP26 इति सम्मेलने अपि सहभागं करिष्यति। उपवेशने भारत पेरिस निर्णयस्य दिङ्निर्देशान् प्रवर्तयितुं भविष्यति चर्चा। जलवायु संरक्षणयुतायाः प्रौद्योगिकी स्वीकर्तुं किञ्च वैश्विकतापनोन्नयन सीमितकरणे अपि भविष्यति चर्चा। प्रशासनेन अधिदेशं कोविड प्रतिबन्धाः नवंबर मासस्य 30 दिनाङ्कं यावत् विवर्धिताः। कोविड संक्रमणस्य विवर्धमानस्य आशंकाम् अपि निध्याय प्रशासनेन राज्येषु आयोज्यमानानां सामूहिका योजनानाम् अवधौ अत्यधिकं सुरक्षा निर्माणार्थं प्रकटीकृतः परामर्शः। केन्द्रेण राज्येभ्यः केन्द्रशासित प्रदेशस्य वस्तु सेवाकर क्षतिपूर्तये प्रदत्तः 44,000 कोटि रूप्यकाणां राशिः। क्रूज ड्रग्स इति प्रकरणे अभिनेतुः शाहरुख खानस्य पुत्रेण सह अन्ये आरोपयुताः जनाः बॉम्बे उच्च न्यायालयतः मुक्ताः। तत्रैव उच्च न्यायालयेन NCB इत्यस्य क्षेत्रीय निदेशकं समीर वानखेड़े इत्यमुं प्रदत्तं सौविध्यम् उक्तं च निगडनस्य स्थितौ दिवसत्रयपूर्वं प्राप्स्यते प्रकरणम्। सामाजिक संचार माध्यमः फेसबुक इत्यस्य समवायः मेटा इत्याख्यम् अभवत् नूतनं प्रकरणं। समवायस्य अस्य कार्यकार्याधिकारिणा मार्क ज़करबर्गेन उक्तं यत् समवायः एकः सामाजिक संचार माध्यमेन विवर्ध्य मेटावर्स समवाय भूत्वा एम्बेडेड इंटरनेट इत्यत्र करिष्यति कार्यम्। 20x20 विश्वचषक स्पर्धायाम् ऑस्ट्रेलिया दलेन श्रीलंका दलं 7 क्रीडकहानिपुरस्सरं प्राप्तं द्वितीयवारं जेयम्। प्रतिस्पर्धायाम् अद्य क्रीडिष्यते खेलद्वयम्। अभिवादये, अहमस्मि हेमलता। अत्र भवतां भवतीनां च स्वागतं डीडी न्यूज़ वार्ता प्रसारणेऽस्मिन्। अथ वार्ताः विस्तरेण। प्रधानमन्त्रिणा नरेन्द्रमोदिना इटली देशस्य रोम ब्रिटेन देशस्य ग्लासगो इत्यत्र गमनपूर्वं प्रदत्ते वक्तव्ये उक्तं यत् 29तः 31 अक्टूबर यावत् इटली देशस्य रोम इत्यत्र 16तमे G20 नेतृसम्मेलने भागं ग्रहीष्यति, यत्र सः G20 इत्येषां नेतृभिः सह कोरोना महामारी, सतत विकास, जलवायु परिवर्तनं च अधिकृत्य वैश्विकार्थिकीषु स्वास्थ्य परिष्कार संबद्ध चर्चासु अपि भागग्रहणं करिष्यति। प्रधानमन्त्रिणा उक्तं यत् अवसरः अयं कोरोना महामार्याः प्रकोपस्य अनन्तरं G20 सम्मेलनस्य प्रथमं व्यक्तिगतं शिखर सम्मेलनं भविष्यति, यस्मिन् वर्तमान वैश्विकस्थितेः निरीक्षणाय, महामार्याः अनन्तरं G20 देशानाम् आर्थिकस्थितिं सुदृढीकरणाय, समावेशात्मकरूपेण अर्थव्यवस्थानां पुनः निर्माणाय च महत्वपूर्णः भजते। इटली देशस्य यात्रायाः अवधौ प्रधानमन्त्री नरेन्द्र मोदी पोप फ्रांसिस वर्येण, विदेशमन्त्रिणा कार्डिनल पिएत्रो पारोलिन वर्येण सह अपि मेलितुं वेटिकन सिटी इत्यत्र गमिष्यति। ब्रिटेन यात्रायां निरतः प्रधानमन्त्री नरेन्द्र मोदी ग्लासगो इत्यत्र जलवायु परिवर्तन विषये संयुक्त राष्ट्रस्य फ्रेमवर्क कन्वेन्शन इत्यत्र COP20 सम्मेलने भागं भजिष्यति, यत्र एषः नवंबर मासस्य प्रथमे द्वितीये च दिनाङ्के विश्वस्य 20+ राष्ट्राध्यक्षैः सह वर्ल्ड लीडर्स समिट इत्याख्यस्य
COP20 इत्यस्य उच्चस्तरीयसम्मेलने भागग्रहणं करिष्यति। प्रधानमन्त्रिणा उक्तं यत् प्रकृत्या सह सद्भावपरम्परा अस्ति अस्माकं परम्परा, अतः वयं स्वकीयस्य ग्रहणस्य प्रति गभीरसम्मानस्य संस्कृतेः अनुरूपं स्वच्छ नवीकरणीय ऊर्जसः ऊर्जादक्षतायाः नवीकरणस्य जैवविविधतायाः च विस्तारं प्रति महत्त्वपूर्णं कार्याचरणं कुर्मः। तेन अग्रे उक्तं यत् भारतं स्थापितस्य अक्षय ऊर्जसः पवनसौर ऊर्जसः च क्षमताविषये विश्वस्य शीर्षेषु देशेषु अन्यतमः अस्ति। वित्तमन्त्री निर्मला सीतारमणः अद्य रोमे G20 देशानां वित्त-स्वास्थ्यमन्त्रिणां च उपवेशने भागं ग्रहीष्यति। अस्मिन् सम्मेलने कोविड महामारीम् अवरोद्धुम् उपायेषु चर्चा भविष्यति। प्रधानमन्त्री नरेन्द्र मोदी ह्यः रात्रौ इटली ब्रिटेन देशयोः यात्राम् आरब्धवान्। प्रधानमन्त्री मोदी इटली देशे G20 शिखरसम्मेलने सम्मिलितो भविष्यति। तत्रैव सः ब्रिटेन देशस्य ग्लासगो इत्यत्र COP26 सम्मेलने अपि सम्मिलितः भविष्यति। G20 शिखरसम्मेलने आर्थिक सामाजिक स्वास्थ्य विषयेषु गहन चर्चा भविष्यति। कोरोना महामार्याः परं विश्वं पुनः सम्यक्तया कार्यं कुर्यात्, एतदर्थं कथं मिलित्वा कार्यं भवेत्, अस्य उपरि अपि विचारः भविष्यति। अस्मात् मञ्चात् श्रीमोदी भारतस्य विचारं प्रस्तोष्यति। आसियान देशैः सह भारतस्य मित्रतायाः सन्दर्भे विगतदिवसः महत्वपूर्णः आसीत्। प्रधानमन्त्रिणा नरेन्द्र मोदिना 18तमः आसियान भारत शिखरसम्मेलनं सम्बोधितम्। प्रधानमन्त्रिणा इण्डो पैसिफिक इति क्षेत्रसम्बन्धे भारतस्य पक्षं पुनः प्रमुखता प्रस्तुतं। तथैव एक्ट ईस्ट इति नीतेः माध्यमेन आसियान देशैः सह विवर्धमानानां सम्बन्धानाम् अपि उल्लेखः कृतः। प्रधानमन्त्रिणा नरेन्द्र मोदिना आशा व्यक्तीकृता यत् कोविड अवधौ भारत आसियान मित्रता भविष्ये सर्वान् अपि सम्बन्धान् सुदृढीकरिष्यति, किञ्च जनैः सह सद्भावनायाः आधारः अपि निर्मास्यति। तेन विषये अस्मिन् अपि बलं प्रदत्तं यत् भारत आसियानयोः मध्ये सहस्रशः वर्षाणां जीवन्तसम्बन्धस्य इतिहासः साक्षी अस्ति। कोविड-19 महामारी के कारण हम सभी को अनेक चुनौतियों से जूझना पड़ा, लेकिन यह चुनौतीपूर्ण समय भारत आसियान मित्रता की कसौटी भी रहा। कोविड के काल में हमारा आपसी सहयोग, आपसी संवेदना भविष्य में हमारे संबंधों का बल देते रहेंगे। हमारे लोगों के बीच सद्भावना का आधार रहेंगे। इतिहास गवाह है कि भारत और आसियान के बीच हजारों साल से जीवंत संबंध रहे हैं। केन्द्रीय गृहमन्त्रालयेन कोविड महामार्याः प्रसारम् अपसारणाय अधिदेशं प्रभावितः नवंबर मासस्य 30 दिनाङ्कं यावत् विवर्धिताः। इतः पूर्वं मन्त्रालयेन राज्यानि केन्द्रशासितप्रदेशाः च निरीक्षणाय, अभिज्ञानाय, उपचाराय, सूच्यौषधीकरणाय, कोविड उपयुक्त व्यवहार सम्बन्धेषु 5 नीतिषु अपि ध्यानकेन्द्रीकरणार्थम् उक्तम्। कोविड संक्रमणस्य विवर्धनस्य आशंकां निध्याय मन्त्रालयेन राज्येभ्यः सामूहिका योजनानाम् अवधौ अत्यधिकं सुरक्षा निर्मातुम् अध्यर्थितम् अस्ति। प्रधानमन्त्री नरेन्द्र मोदी नवंबर मासस्य 5 दिनाङ्के उत्तराखण्ड स्थितस्य भगवतः श्री केदारनाथस्य अर्चनायै यात्रानिरतः भविष्यति। पूजार्चना विधिं सम्पाद्य एषः जगद्गुरोः आदिशङ्कराचार्यस्य समाधेः उद्घाटनमपि करिष्यति। तदनु अद्वै वेदांत प्रसारकस्य आदिशङ्कराचार्यस्य प्रतिमायाः अनावरणम् अपि करिष्यति। 13 वर्षे जाते जलप्रकोपेण क्षतिग्रस्तकारणेन समाधेः अस्याः पुनर्निर्माणं कृतम्। सम्पूर्णमपि पुनर्निर्माणकार्यं प्रधानमन्त्रिणः मार्गदर्शने एव जातं, यस्मिन् स्वयमेव प्रधानमन्त्रिणा परियोजनायाः प्रगतेः निरन्तरं समीक्षा निरीक्षणं च विहितम् आसीत्।
प्रधानमन्त्री सरस्वती आस्था पथ इत्याख्यस्य निर्माणस्य अपि पर्यवेक्षणं करोति। तत्रैव प्रधानमन्त्री जनसभाम् एकाम् अपि सम्बोधयिष्यति। एषः पूर्णतां गतानां 4 परियोजनानाम् अपि उद्घाटनं करिष्यति, यासु परियोजनासु सरस्वती पुष्ता दीवार आस्था पथ घट्टश्च मंदाकिनी पुष्ता दीवार आस्थापथं तीर्थपुरोहितावासः मंदाकिन्यां नद्यां निर्मितः गरुडचट्टी सेतुः च सम्मिलिताः सन्ति। एताः परियोजनाः 30 कोटि रूप्यकैः अधिकमूल्यात्मिकाः सन्ति। प्रधानमन्त्री नरेंद्र मोदी संगम घट्ट पुनर्विकासः प्राथमिक चिकित्सा केन्द्रं पर्यटक सुविधा केन्द्रं प्रशासनिक कार्यालयं चिकित्सालयम् अतिथिगृहद्वयम् आरक्षी स्थानकं मंदाकिनी आस्थापथं सरस्वती नागरिक सुविधा भवनं च सहितं अनेकासां परियोजनानाम् अपि आधारशिलां स्थापयिष्यति। यासाम् आहत्य 80 कोटि रूप्यकाणां परियोजना सम्पन्नता मूल्यमस्ति। कश्मीरस्य प्रसिद्ध सेव महोत्सवस्य आरम्भः जातः। अस्मिन् अवसरे जम्मूकश्मीरस्य उपराज्यपालः मनोज सिन्हा, केन्द्रीय कृषि राज्यमन्त्री कैलाशः च उपस्थितौ आस्ताम्। अस्मिन् कार्यक्रमे दृश्यश्रव्य परान्तर्जालीय माध्यमेन केन्द्रीय कृषि मंत्री नरेंद्र सिंह तोमरः अपि सम्मिलितः आसीत्। केन्द्र प्रशासनं जम्मू कश्मीर प्रशासनं च सेवफल उत्पादकेभ्यः नैकाः योजनाः चालयतः, येषां लाभः राज्यस्य नागरिकाः स्वीकुर्वन्ति। स्वतन्त्रतायाः अमृत महोत्सवस्य पुलिस स्मृति दिवस अवसरे च अक्टोबर मासस्य 21तः 30 दिनाङ्कं यावत् देशस्य आरक्षि वीरभटेभ्यः सम्मानं दीयते। गुरुवासरे राष्ट्रीय आपत्मोचन बलस्य वीरभटेभ्यः सम्मानं प्रदत्तम्। अस्मिन् अवसरे वीरभटानां कुटुम्बजनाः अपि सम्मिलिताः। रक्षामन्त्रिणा राजनाथ सिंहेन ह्यः चण्डीगढे टर्मिनल बैलिस्टिक रिसर्च लैबोरेटरी इत्यस्य आयोजिते कार्यक्रमे उक्तं यत् प्रधानमन्त्रिणः नरेंद्र मोदिनः कुशल नेतृत्वे कार्यं करोति, यस्मिन् वैयक्तिक क्षेत्राणां जनानां देशस्य प्रगतये योगदानं सम्मानस्य दृष्ट्या स्वीक्रियते सुतराम्। तेन अग्रे उक्तं यत् कक्षाद्वयेन आरब्धा टर्मिनल बैलिस्टिक रिसर्च लैबोरेटरी इति प्रयोगशाला अद्य देशं महत्वपूर्णा रक्षा प्रौद्योगिकी क्षमतायुता निर्मिता अस्ति। TBRL द्वारा डिजिग्नेटेड, डिजाइंड और डेवलप्ड यह ग्रेनेड इंडियन आर्म फोर्सेस में शामिल प्राइवेट सेक्टर द्वारा निर्मित यह पहला म्यूनिशन था जो हैंडओवर किया गया इकोनॉमिक एक्सप्लोसिव लिमिटेड नागपुर के द्वारा। और इस ग्रेनेड की सेफ्टी और परफॉर्मेंस पैरामीटर्स इसे वास्तव में वर्ल्ड क्लास बनाते हैं। ये वर्ल्ड क्लास के इसके परफॉर्मेंस और पैरामीटर्स थे और ये हमारे साइंटिस्ट और प्रोडक्शन एजेंसी की कैपेबिलिटीज का क्लियर डिमॉन्स्ट्रेशन है। सामाजिक संचार माध्यमः फेसबुक इत्यस्य समवायः मेटा इत्याख्यम् अभवत् नूतनं प्रकरणम्। समवायस्य अस्य कार्यकार्याधिकारिणा मार्क जकरबर्गेन उक्तं यत् समवायः एकः सामाजिक संचार माध्यमेन विवर्ध्य मेटावर्स समवाय भूत्वा एम्बेडेड इंटरनेट इत्यत्र करिष्यति कार्यम्। सम्पूर्णेऽपि देशे कोरोना सूच्यौषधीकरणस्य गतिं वर्धयितुं प्रशासनेन नवंबर मासस्य 2 दिनाङ्कात् प्रारभ्य डिसेम्बर मासस्य 2 दिनाङ्कं यावत् प्रतिगृहं महासूच्यौषधीकरणाभियानस्य आरम्भः करिष्यते। अस्मिन् अभियानस्य अन्तर्गतं जनानां गृहेषु गत्वा ये जनाः सूच्यौषधप्रदानेन रहिताः उत वा एकं सूच्यौषधं प्राप्तवन्तः तेभ्यः सूच्यौषधीकरणं तेषामेव गृहे गत्वा करिष्यते। अस्य अभियानान्तर्गतं 12 कोटि जनाः एतादृशाः सन्ति येभ्यः द्वितीयं सूच्यौषधं प्रदास्यते। केन्द्र प्रशासनेन सर्वेभ्यः राज्येभ्यः प्रतिगृहं गत्वा सूच्यौषधीकरणस्य अध्यर्थना कृता। केन्द्र प्रशासनं कोरोना सूच्यौषधि उत्पादक समवायेभ्यः नवंबर मासे 30 कोटिः कोरोनारोधी सूच्यौषधानि प्राप्स्यन्ते। एतदन्तर्गतं केन्द्र प्रशासनं 6 कोटि कोवैक्सीन
द्वाविंशति कोटि कोविशील्ड किंच 2 कोटि जायकोव डी इत्याख्यानि सूच्यौषधानि प्राप्स्यन्ते। एतैः सूच्यौषधैः नवंबर मासे आरम्भमाणस्य प्रतिगृहं यावत् महासूच्यौषधीकरणाभियानस्य साफल्ये अत्यधिकं योगदानं प्राप्स्यते। विश्वस्मिन्नपि विश्वे कोरोना संक्रमणस्य प्रकरणानि 62,24 कोटितः विवर्ध्य अधिकानि जातानि। अनेन संक्रमणेन अधुना यावत् 95,950 लक्षतः अधिकानां जनानां मृत्युः जातः। सम्यक् उपचारानन्तरं सम्पूर्णे अपि विश्वे 31,22 कोटिः जनाः स्वस्थाः अपि जाताः सन्ति। कोरोना संक्रमण कारणेन सर्वेषु अत्यधिक प्रभावित देशेषु अमेरिका अग्रगण्यः अस्ति। अमेरिकायां कोरोना संक्रमण प्रकरणेषु आहत्य 66,04 कोटि संख्याकाः जनाः अधिकाः सन्ति। अमेरिकायां कोरोना संक्रमण कारणेन मृतकानां संख्या 63,7 लक्षतः अधिकाः जाताः। 20x20 विश्वचषक स्पर्धायाम् ऑस्ट्रेलिया दलेन श्रीलंका दलं 7 क्रीडकहानि पुरस्सरं प्राप्तं द्वितीयवारं जेयम्। प्रतिस्पर्धायाम् अद्य क्रीडिष्यते खेलद्वयम्। प्रथमं द्वन्द्वं वेस्ट इण्डीज़ बांग्लादेशयोः मध्ये भविष्यति, तत्रैव द्वितीयद्वन्द्वं पाकिस्तान अफगानिस्तानयोः मध्ये भविष्यति। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।